नमो भगवते वासुदेवाय। अथ 83तमोऽध्यायः। श्रीशुक उवाच तथानुगृह्य भगवान् गोपीनां स गुरुर्गतिः युधिष्ठिरमथापृच्छत् सर्वांश्च सुहृदो व्ययम्। त एवं लोकनाथेन परिपृष्टाः सुसत्कृताः प्रत्युचुर्हृष्टमनसस्तत्पादेक्षाहतां हसः। कुतो शिवं त्वच्चरणाम्बुजासवं महन्मनस्तो मुखनिःसृतं क्वचित् पिबन्ति ये कर्णपुटैरलं प्रभो देहं भृतां देहकृदस्मृतिच्छिदम्। हित्वात्मधाम विधुतात्मकृतत्र्यवस्था मानन्दसम्प्लवमखण्डमकुण्ठबोधम्। कालोपसृष्टनिगमावन आत्तयोग मायाकृतिं परमहंसगतिं नताः स्म। ऋषिरुवाच इत्युत्तमश्लोकशिखामणिं जने स्वभिष्टुवत् स्वन्धककौरवस्त्रियः समेत्य गोविन्दकथामिथो गृह्णन्स्त्रिलोकगीताः शृणु वर्णयामि ते। द्रौपद्युवाच हे वैदर्भ्यच्युतो भद्रे हे जाम्बवति कौसले हे सत्यभामे कालिन्दि शैब्ये रोहिणि लक्ष्मणे हे कृष्णपत्न्य एतन्नो ब्रूतवो भगवान् स्वयम्। उपये मे यथालोकमनुकुर्वन् स्वमायया। रुक्मिण्युवाच चैद्यायमार्पयितुमुद्यतकार्मुकेषु राजस्वजेयभटशेखरिताङ्घ्रिरेणुः निन्ने मृगेन्द्र इव भागमजावियूथात् तच्छ्रीनिकेतचरणोऽस्तु ममार्चनाय। सत्यभामोवाच यो मे सनाभिवधतप्तहृदा ततेन लिप्ताभिशापमपमार्ष्टुमुपाजहार। जित्वर्क्षराजमथरत्नमदात् सतेन भीतः पिता दिशत मां प्रभवेऽपि दत्ताम्। जाम्बवत्युवाच प्राज्ञाय देहकृदमुं निजनाथदेवं सीतापतिं तृणवहान्यमुनाभ्ययुध्यत्। ज्ञात्वा परीक्षित उपाहरदर्हणं मां पादौ प्रगृह्य मणिना हममुष्यदासी। कालिन्द्युवाच तपश्चरन्तीमाज्ञाय स्वपादस्पर्शनाशया सख्योपेत्याग्रहीतपाणिं योऽहं तद्गृहमार्जनि। मित्रविन्दोवाच यो मां स्वयंवर उपेत्य विजित्य भूपान् निन्ने स्वयूथगमिवात्मबलिं द्विपारिः। भ्रातॄंश्च मेऽपकुरुतः स्वपुरं श्रियौकस्तस्यास्तु मेऽनुभवमङ्घ्र्यवने जनत्वम्। सत्योवाच सप्तोक्षणोति बलवीर्यसुतीक्ष्णशृङ्गान् पित्रा कृतान् क्षितिपवीर्यपरीक्षणाय। तान् वीरदुर्मदहनस्तरसा निगृह्य क्रीडन् बबन्धः यथा शिशवो जतोकान्। य इत्थं वीर्यशुल्कां मां दासीभिश्चतुरङ्गिणीं पथि निर्जित्य राजन्यान् निन्ने तद्दास्यमस्तु मे। भद्रोवाच पिता मे मातुलेयाय स्वयमाहूय दत्तवान् कृष्णाय तच्चित्ता मक्षौहिण्या सखीजनैः। अस्य मे पादसंस्पर्शो भवेज्जन्मनि जन्मनि कर्मभिर्भ्राम्यमाणाया
येन तच्छ्रेयात्मनः। लक्ष्मणोवाच ममापि राज्ञच्युतजन्मकर्म श्रुत्वा मुहुर्नारदगीतमासः चित्तं मुकुन्दे किल पद्महस्तया वृतः सुसंमृश्य विहाय लोकपान् ज्ञात्वा मम मतं साध्वी पिता दुहितृवत्सलः बृहत्सेन इति ख्यातस्तत्रोपायमचीकरत् यथा स्वयंवरे राज्ञी मत्स्यः पार्थेप्सया कृतः अयं तु बहिराच्छन्नो दृश्यते सजले पुरम् श्रुत्वैतत्सर्वतो भूपा आययुर्मत्पितुः परम् सर्वास्त्रशस्त्रतत्त्वज्ञाः सोपाध्यायाः सहस्रशः पित्रा सम्पूजिताः सर्वे यथा वीर्यं यथा वयः आददुः ससरं चापं वेद्धुं पर्षदि मध्ययः आदाय व्यसृजन् केचित् सज्यं कर्तुमनीश्वराः आकोटिज्यां समुत्कृष्य पेतुरेके मुना हताः सज्यं कृत्वा परे वीरा मागधाम्बष्ठचेदिपाः भीमो दुर्योधनः कर्णो नाविन्दंस्तदवस्थितिम् मत्स्याभासं जले वीक्ष्य ज्ञात्वा च तदवस्थितिम् पार्थो यत्तो सृजद्बाणं नाच्छिनत्पस्पृशे परं राजन्येषु निवृत्तेषु भग्नमानेषु मानिषु भगवान् धनुरादाय सज्जं कृत्वाथ लीलया तस्मिन् सन्धाय विशिखं मत्स्यं वीक्ष्य सकृज्जले छित्त्वेषुणा पातयत्तं सूर्ये चाभिजितिस्थिते दिवि दुन्दुभयो नेदुर्जयशब्दयुता भुवि देवाश्च कुसुमासारान् मुमुचुर्हर्षविह्वलाः तदरङ्गमाविशमहं कलनूपुराभ्यां पद्भ्यां प्रगृह्य कनकोज्ज्वलरत्नमालां नूतने निवीय परिधाय च कौशिकाग्रे सव्रीडहासवदना कबरीधृतस्रक् उन्नीय वक्त्रमुरुकुन्तलकुण्डलत्विड् गण्डस्थलं शिशिरहासकटाक्षमोक्षैः राज्ञो निरीक्ष्य परितः सनकैर्मुरारे रंसेऽनुरक्तहृदया निदधे स्वमालां तावन्मृदङ्गपटहाः शङ्खभेर्यानकादयः निनेदुर्नटनर्तक्यो न नृतुर्गायका जगुः एवं वृते भगवति मयेशे नृपयूथपाः न सेहिरे याज्ञसेनि स्पर्धन्तो हृच्छयातुराः मां तावद्रथमारोप्य हयरत्नचतुष्टयं सार्ङ्गमुद्यम्य सन्नद्धस्तस्थावाजौ चतुर्भुजः दारुकश्चोदयामास काञ्चनोपस्करं रथं मिषतां भूभुजां राज्ञी मृगाणां मृगराडिव तेऽन्वसज्जन्तराजन्या निषेद्धुं पथि केचन संयत्ता उद्धृते श्वासा ग्रामसिंहा यथा हरिं ते सार्ङ्गच्युतबाणौघैः कृत्तबाह्वङ्घ्रिकन्धराः निपेतुः प्रधने केचि देके सन्त्यज्य दुद्रुवुः ततः पुरीं यदुपतिरत्यलङ्कृतां रविच्छदध्वजपटचित्रतोरणां कुशस्थलीं दिवि भुवि चाभिसंस्तुतां समाविशत्तरणिरिव स्वकेतनं
पिता मे पूजयामास सुहृत्सम्बन्धिबान्धवान् महार्हवासोऽलङ्कारैः शय्यासनपरिच्छदैः दासीभिः सर्वसम्पद्भिर्भटे भरथवाजिभिः आयुधानि महार्हाणि ददौ पूर्णस्य भक्तितः आत्मा रामस्य तस्येमा वयं वै गृहदासिकाः सर्वसङ्गनिवृत्त्याद्धा तपसा च बभूविम महिष्य ऊचुः भौमं निहत्य सगणं युधितेन रुद्धा ज्ञात्वाथ नः क्षितिजये जितराजकन्याः निर्मुच्य संसृतिविमोक्षमनुस्मरन्तीः पादाम्बुजं परिणिनाय याप्तकामः न वयं साध्विसाम्राज्यं स्वाराज्यं भौज्यमप्युत वैराज्यं पारमेष्ठ्यं च आनन्त्यं वा हरेः पदं कामयामः एतस्य श्रीमत्पादरजः श्रियः कुचकुङ्कुमगन्धाढ्यं मूर्ध्ना वोढुं गदाभृतः व्रजस्त्रियो यद्वाञ्छन्ति पुलिन्द्यस्त्रिणवीरुधः गावश्चारयतो गोपाः पादस्पर्शं महात्मनः श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे 83तमोऽध्यायः।